Hare Krishna, everyone. We are learning Srimad Bhagavatam, important verses. We are now in the 10th canto. Today we will start from 12th chapter of 10th canto, 11th verse. So, all of you repeat after me. Om Namo Bhagavate Vasudevaya. ॐ ॐ नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। Chapter 12, the killing of the demon Aghasura. 11th verse, repeat after me. Itham इत्थं tatam सतां brahma ब्रह्म sukha सुख anubhutya अनुभूत्या dasyam दास्यं gatanam गतानां para पर daivatena दैवतेन maya माया ashritanam आश्रितानां para पर darakena दारेण sakam साकं vijahruhu विजगृहुः vijahruhu निजगृहुः krita कृत punya पुण्य punjaha. पुञ्जाः Let us see the meaning first. Those who are engaged in self-realization, appreciating the Brahman effulgence of the Lord, and those who engaged in devotional service, accepting the Supreme Personality of Godhead as the Master, as well as those who are under the clutches of Mahaya, I think it may be Mahamaya, I'm not sure, thinking of the Lord Mayaya, maybe like that, in the clutches of Mayaya, thinking the Lord as an ordinary person, cannot understand that certain exalted personalities, after accumulating volumes of pious activities, are now playing with the Lord in friendship as cowherd boys. So let us learn line by line. Itham satam brahma sukhanubhutya सतां ब्रह्मसुखानुभूता dasyam gatana paradaivatena दास्यं परदैवतेन dasyam gatanam paradaivatena परदैवतेन mayashritanam naradarakena मायाश्रितानां sakam vijahru krita punya punjaha. पुण्यपुञ्जाः Ittam satam brahma sukhanubhutya dasyam gatanam paradaivatena. इत्थं सतां ब्रह्मसुखानुभूत्या ब्रह्मसुखानुभूत्यास्तानां दैवतेन Mayashritanam naradarakena sakam vijahru krita punya punjaha. नरधारकेण शाकं विजगृहुः पुण्यपुञ्जाः पुण्यपुञ्जाः
पूरा श्लोक। इत्थं सतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेन साकं विजहृ कृतपुण्यपुञ्जाः। इत्थं सतां सतां ब्रह्म सुखानुभूत्या गतानां परदैवतेन मया चितानां नरदारकेण साकं विजयपुण्यपुञ्जाः। Yes, let us learn line by line in the tune. इत्थं सतां ब्रह्म सुखानुभूत्या इत्थं सतां ब्रह्म सुखानुभूत्या इत्थं सतां ब्रह्म सुखानुभूत्या इत्थं शतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेन मायाश्रितानां नरदारकेन साकं विजहृकृतपुण्यपुञ्जाः। साकं विजहृकृतपुण्यपुञ्जाः। दो लाइन। इत्थं सतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन इत्थं सतां ब्रह्म सुखानुभूत्या इत्थं सतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन इत्थं ब्रह्म सुखानुभूत्या मायाश्रितानां नरदारकेण साकं विजहृकृतपुण्यपुञ्जाः। मायाश्रितानां नरदारकेण साकं विजहृकृतपुण्यपुञ्जाः। पूरा श्लोक। इत्थं सतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं विजहृकृतपुण्यपुञ्जाः। इत्थं सुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं विजहृकृतपुण्यपुञ्जाः। इत्थं
इत्थं सतां ब्रह्म सुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं विजहृत्कृतपुण्यपुञ्जाः इत्थं शतां शतां ब्रह्मसुखानुभूत्यास्यं गतानां परदैवतेन शकं विजर्भुञ्जाः Next verse. It is from chapter 14, Brahma's prayer to Lord Krishna. So we'll see word by word first. Jnane prayasam udapasya namantaha eva जीवन्ति सत्मुखारितां भवदीय वार्तां ताने स्थिताः श्रुतिगतां तनु वाक् मनोभिः ये प्रायशाः अजित जितः अपि असि तैः त्रैलोक्याम्. Let us see the meaning. Those who, even after remaining situated in their established social positions, throw away the process of speculative knowledge and with their body, words, and mind offer all respects to descriptions of your personality and activities, dedicating their lives to these narrations, which are vibrated by you personally and by your pure devotees, certainly conquer your lordship, although you are otherwise unconquerable by anyone within the three worlds. अभी ये ट्यून में सीखेंगे लाइन बाय लाइन. ज्ञाने प्रयासम उदपास्य नमन्त एव. ये श्लोक थोड़ा टफ है, दो बार करेंगे एक लाइन. ज्ञाने प्रयासम उदपास्य नमन्त एव. जीवन्ति सन्मुखरितां भवदीय वार्तां जीवन्ति Listen properly and repeat. जीवन्ति सन्मुखरितां भवदीय वार्तां. जीवन्ति सन्मुखरितां
स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिः ताने गतां तनुवान् मनोभिः स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिः स्थाने श्रुतिगतां तनुवान् मनोभिः और एक बार बोलता हूँ, some people still make mistakes. स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिः स्थाने श्रुतिगतां तनुवान् मनोभिः ये प्रायशोजिता जितोप्यसि तैस्त्रिलोक्याम् ये प्रायशो थोड़ा और भी ब्रेक करके सीखते हैं। ये प्रायशोजित जितोप्यसि तैस्त्रिलोक्याम् ये प्रायशोजित जितोप्यसि तैस्त्रिलोक्याम् दो लाइन। ज्ञाने प्रयासम् उदपास्य नमन्त एव जीवन्ति मुखरितां भवदीयवार्ताम् ज्ञाने स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिः ये प्रायशोजितोप्यसि तैस्त्रिलोक्याम् पूरा श्लोक अच्छी तरह से सुनकर दोहराना। ज्ञाने प्रयासम् उदपास्य नमन्त एव जीवन्ति सन्मुखरितां भवदीयवार्ताम् स्थाने स्थिता श्रुतिगतां तनुवान्मनोभिः ये प्रायशोजितोप्यसि तैस्त्रिलोक्याम् Hare Krishna. There is not enough time for learning this in the tune. So next class we will learn this in the tune, and also revision will be taken in the next class, previous shloka and this shloka. So now today, after me, say Hare Krishna, and then recording can be stopped. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare
राम हरे राम हरे राम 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 हरे हरे राम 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 हरे हरे